प्रिय भक्तों, आज हम आपको बागेश्वर बालाजी महाराज जी के प्रिय दिन मंगलवार को हनुमान जी महाराज का एक ऐसा चमत्कारी मंत्र बताने जा रहे हैं जिसके श्रवण मात्र से आपका रोम रोम जाग उठेगा। उसी तरह जब आप हनुमान जी के सामने यह मंत्र जाप करेंगे तो हनुमान जी को भी ऐसा ही एहसास होगा। अगर आप इस रामायण जय मंत्र का जाप या श्रवण 108 बार कर लेते हैं तो हनुमान जी इतने प्रसन्न हो जाएंगे कि आप जो चाहे उनसे मांग लेना। हनुमान जी सबका भला करने वाले हैं। उन्होंने लक्ष्मण के प्राण बचाए थे। उन्होंने माता सीता को अयोध्या वापस लाने के लिए अथक प्रयास किया था। श्री बालाजी महाराज हमारे ब्रह्मांड में मौजूद 5 तत्वों में से एक वायु तत्व के पुत्र हैं। वायु का संचार हमारे शरीर में निरंतर चलता ही रहता है, तो आप समझ ही गए होंगे कि महाबली हनुमान हमारे कितने निकट हैं। आपको बस अपने मन में उनको स्मरण करना है, फिर देखिए कैसे उनकी कृपा होती है। अगर आप गरीबी के महाकलंक को अपने पर से हटा नहीं पा रहे हैं तो हनुमान जी का यह मंत्र आपको बचा सकता है। आज के समय हर किसी पर कर्ज का बोझ है, तो आप सच्चे मन से हनुमान जी का ध्यान करके इस मंत्र का श्रवण करें, सब कुछ ठीक हो जाएगा। यह मंत्र कंठस्थ करना मुश्किल है, तो निरंतर श्रवण से आप इसे कंठस्थ भी कर पाएंगे और साथ में आप बालाजी महाराज की अपार कृपा भी पाएंगे। तो आइए बालाजी महाराज जी के इस महामंत्र का श्रवण कर लेते हैं। बस आपको इस मंत्र को अपने घर या दुकान पर मोबाइल फोन में चलाकर श्रवण करना है, साथ ही महाबली के पवित्र स्वरूप को निहारना है और ध्यान रहे कि इस मंत्र को पूरा 108 बार या इससे भी ज्यादा श्रवण करें। वीडियो पसंद आए तो दिल से एक लाइक जरूर करें और हमारे चैनल मंत्र का ज्ञान को सब्सक्राइब अवश्य करें। कमेंट में जय हनुमान लिखना न भूलें। मंत्र इस प्रकार है। जयते बिलो रामो लक्ष्मणश्च महाबलः राजा जयति सुग्रीवो राघवेणा विपालितः दासोऽहं कौसलेन्द्रस्य रामस्याक्लिष्टकर्मणः हनुमान् शत्रुसैन्यानां निहन्ता मारुतात्मजः नारावण सहस्रं मे युद्धे प्रतिबलं भवेत् शिलाभिस्तुप्रहर्ता पादपैश्च सहस्रशः अर्दयित्वा पुरी लंकां विवाद्य च मैथिलीं समृद्धार्थो गमिष्यामि विपतां सर्वरक्षसाम्। जयते बिलो रामो लक्ष्मणश्च महाबलः राजा जयति सुग्रीवो राघवेणा विपालितः दासोऽहं कौसलेन्द्रस्य रामस्याक्लिष्टकर्मणः हनुमान् शत्रुसैन्यानां निहन्ता मारुतात्मजः नारावण सहस्रं मे युद्धे प्रतिबलं भवेत् शिलाभिस्तुप्रहर्ता पादपैश्च सहस्रशः अर्दयित्वा पुरी लंकां विवाद्य च मैथिलीं समृद्धार्थो गमिष्यामि विपतां सर्वरक्षसाम्। जयते बिलो रामो लक्ष्मणश्च महाबलः राजा जयति सुग्रीवो राघवेणा विपालितः दासोऽहं कौसलेन्द्रस्य रामस्याक्लिष्टकर्मणः हनुमान् शत्रुसैन्यानां निहन्ता मारुतात्मजः नारावण सहस्रं मे युद्धे प्रतिबलं भवेत् शिलाभिस्तुप्रहर्ता पादपैश्च सहस्रशः अर्दयित्वा पुरी लंकां विवाद्य च मैथिलीं समृद्धार्थो गमिष्यामि विपतां सर्वरक्षसाम्। जयते बिलो रामो लक्ष्मणश्च महाबलः राजा जयति सुग्रीवो राघवेणा विपालितः दासोऽहं कौसलेन्द्रस्य रामस्याक्लिष्टकर्मणः हनुमान् शत्रुसैन्यानां निहन्ता मारुतात्मजः नारावण सहस्रं मे युद्धे प्रतिबलं भवेत् शिलाभिस्तुप्रहर्ता पादपैश्च सहस्रशः अर्दयित्वा पुरी लंकां विवाद्य च मैथिलीं समृद्धार्थो गमिष्यामि विपतां सर्वरक्षसाम्। जयते बिलो रामो लक्ष्मणश्च महाबलः राजा जयति सुग्रीवो राघवेणा विपालितः दासोऽहं कौसलेन्द्रस्य रामस्याक्लिष्टकर्मणः हनुमान् शत्रुसैन्यानां निहन्ता मारुतात्मजः
नारावण सहस्रम मे युधे प्रतिबलं भवेत् शिलाभिस्तु प्रहर्ता पादपैश्च सहस्रश अर्दयित्वा पुरी लंकां विवाद्य च मैथिलीं समृतार्थो गमिष्यामि विपतां सर्वरक्षसाम्। जयते बोलो रामो लक्ष्मणश्च महाबलः राजा जयति सुग्रीवो राघवेणाभिपालितः दासोऽहं कौसलेन्द्रस्य रामस्याक्लिष्टकर्मणः हनुमान् शत्रुसैन्यानां निहन्तार्मारुतात्मजः नारावण सहस्रं मे युधे प्रतिबलं भवेत् शिलाभिस्तु प्रहर्ता पादपैश्च सहस्रश अर्दयित्वा पुरी लंकां विवाद्य च मैथिलीं समृतार्थो गमिष्यामि विपतां सर्वरक्षसाम्। जयते बोलो रामो लक्ष्मणश्च महाबलः राजा जयति सुग्रीवो राघवेणाभिपालितः दासोऽहं कौसलेन्द्रस्य रामस्याक्लिष्टकर्मणः हनुमान् शत्रुसैन्यानां निहन्तार्मारुतात्मजः नारावण सहस्रं मे युधे प्रतिबलं भवेत् शिलाभिस्तु प्रहर्ता पादपैश्च सहस्रश अर्दयित्वा पुरी लंकां विवाद्य च मैथिलीं समृतार्थो गमिष्यामि विपतां सर्वरक्षसाम्। जयते बोलो रामो लक्ष्मणश्च महाबलः राजा जयति सुग्रीवो राघवेणाभिपालितः दासोऽहं कौसलेन्द्रस्य रामस्याक्लिष्टकर्मणः हनुमान् शत्रुसैन्यानां निहन्तार्मारुतात्मजः नारावण सहस्रं मे युधे प्रतिबलं भवेत् शिलाभिस्तु प्रहर्ता पादपैश्च सहस्रश अर्दयित्वा पुरी लंकां विवाद्य च मैथिलीं समृतार्थो गमिष्यामि विपतां सर्वरक्षसाम्। जयते बोलो रामो लक्ष्मणश्च महाबलः राजा जयति सुग्रीवो राघवेणाभिपालितः दासोऽहं कौसलेन्द्रस्य रामस्याक्लिष्टकर्मणः हनुमान् शत्रुसैन्यानां निहन्तार्मारुतात्मजः नारावण सहस्रं मे युधे प्रतिबलं भवेत् शिलाभिस्तु प्रहर्ता पादपैश्च सहस्रश अर्दयित्वा पुरी लंकां विवाद्य च मैथिलीं समृतार्थो गमिष्यामि विपतां सर्वरक्षसाम्। जयते बोलो रामो लक्ष्मणश्च महाबलः राजा जयति सुग्रीवो राघवेणाभिपालितः दासोऽहं कौसलेन्द्रस्य रामस्याक्लिष्टकर्मणः हनुमान् शत्रुसैन्यानां निहन्तार्मारुतात्मजः नारावण सहस्रं मे युधे प्रतिबलं भवेत् शिलाभिस्तु प्रहर्ता पादपैश्च सहस्रश अर्दयित्वा पुरी लंकां विवाद्य च मैथिलीं समृतार्थो गमिष्यामि विपतां सर्वरक्षसाम्। जयते बोलो रामो लक्ष्मणश्च महाबलः राजा जयति सुग्रीवो राघवेणाभिपालितः दासोऽहं कौसलेन्द्रस्य रामस्याक्लिष्टकर्मणः हनुमान् शत्रुसैन्यानां निहन्तार्मारुतात्मजः नारावण सहस्रं मे युधे प्रतिबलं भवेत् शिलाभिस्तु प्रहर्ता पादपैश्च सहस्रश अर्दयित्वा पुरी लंकां विवाद्य च मैथिलीं समृतार्थो गमिष्यामि विपतां सर्वरक्षसाम्। जयते बोलो रामो लक्ष्मणश्च महाबलः राजा जयति सुग्रीवो राघवेणाभिपालितः दासोऽहं कौसलेन्द्रस्य रामस्याक्लिष्टकर्मणः हनुमान् शत्रुसैन्यानां निहन्तार्मारुतात्मजः नारावण सहस्रं मे युधे प्रतिबलं भवेत् शिलाभिस्तु प्रहर्ता पादपैश्च
पादपैश्च सहस्रश अर्दयित्वा पुरी लंकां विवाद्य च मैथिलीं समृद्धार्थो गमिष्यामि विपतां सर्वरक्षसाम्। जयते बिलो रामो लक्ष्मणश्च महाबलः राजा जयति सुग्रीवो राघवेणाभिपालितः दासोऽहं कौसलेन्द्रस्य रामस्याक्लिष्टकर्मणः हनुमान् शत्रुसैन्यानां निहन्तार्मारुतात्मजः नारावण सहस्रं मे युद्धे प्रतिबलं भवेत् शिलाभिस्तु प्रहर्ता पादपैश्च सहस्रश अर्दयित्वा पुरी लंकां विवाद्य च मैथिलीं समृद्धार्थो गमिष्यामि विपतां सर्वरक्षसाम्। जयते बिलो रामो लक्ष्मणश्च महाबलः राजा जयति सुग्रीवो राघवेणाभिपालितः दासोऽहं कौसलेन्द्रस्य रामस्याक्लिष्टकर्मणः हनुमान् शत्रुसैन्यानां निहन्तार्मारुतात्मजः नारावण सहस्रं मे युद्धे प्रतिबलं भवेत् शिलाभिस्तु प्रहर्ता पादपैश्च सहस्रश अर्दयित्वा पुरी लंकां विवाद्य च मैथिलीं समृद्धार्थो गमिष्यामि विपतां सर्वरक्षसाम्। जयते बिलो रामो लक्ष्मणश्च महाबलः राजा जयति सुग्रीवो राघवेणाभिपालितः दासोऽहं कौसलेन्द्रस्य रामस्याक्लिष्टकर्मणः हनुमान् शत्रुसैन्यानां निहन्तार्मारुतात्मजः नारावण सहस्रं मे युद्धे प्रतिबलं भवेत् शिलाभिस्तु प्रहर्ता पादपैश्च सहस्रश अर्दयित्वा पुरी लंकां विवाद्य च मैथिलीं समृद्धार्थो गमिष्यामि विपतां सर्वरक्षसाम्। जयते बिलो रामो लक्ष्मणश्च महाबलः राजा जयति सुग्रीवो राघवेणाभिपालितः दासोऽहं कौसलेन्द्रस्य रामस्याक्लिष्टकर्मणः हनुमान् शत्रुसैन्यानां निहन्तार्मारुतात्मजः नारावण सहस्रं मे युद्धे प्रतिबलं भवेत् शिलाभिस्तु प्रहर्ता पादपैश्च सहस्रश अर्दयित्वा पुरी लंकां विवाद्य च मैथिलीं समृद्धार्थो गमिष्यामि विपतां सर्वरक्षसाम्। जयते बिलो रामो लक्ष्मणश्च महाबलः राजा जयति सुग्रीवो राघवेणाभिपालितः दासोऽहं कौसलेन्द्रस्य रामस्याक्लिष्टकर्मणः हनुमान् शत्रुसैन्यानां निहन्तार्मारुतात्मजः नारावण सहस्रं मे युद्धे प्रतिबलं भवेत् शिलाभिस्तु प्रहर्ता पादपैश्च सहस्रश अर्दयित्वा पुरी लंकां विवाद्य च मैथिलीं समृद्धार्थो गमिष्यामि विपतां सर्वरक्षसाम्। जयते बिलो रामो लक्ष्मणश्च महाबलः राजा जयति सुग्रीवो राघवेणाभिपालितः दासोऽहं कौसलेन्द्रस्य रामस्याक्लिष्टकर्मणः हनुमान् शत्रुसैन्यानां निहन्तार्मारुतात्मजः नारावण सहस्रं मे युद्धे प्रतिबलं भवेत् शिलाभिस्तु प्रहर्ता पादपैश्च सहस्रश अर्दयित्वा पुरी लंकां विवाद्य च मैथिलीं समृद्धार्थो गमिष्यामि विपतां सर्वरक्षसाम्। जयते बिलो रामो लक्ष्मणश्च महाबलः राजा जयति सुग्रीवो राघवेणाभिपालितः दासोऽहं कौसलेन्द्रस्य रामस्याक्लिष्टकर्मणः हनुमान् शत्रुसैन्यानां निहन्तार्मारुतात्मजः नारावण सहस्रं मे युद्धे प्रतिबलं भवेत् शिलाभिस्तु प्रहर्ता पादपैश्च सहस्रश अर्दयित्वा पुरी लंकां विवाद्य च मैथिलीं
समृद्धार्थो गमिष्यामि विपतां सर्वरक्षसाम्। जयते बिलो रामो लक्ष्मणश्च महाबलः राजा जयति सुग्रीवो राघवेणाभिपालितः दासोऽहं कौसलेन्द्रस्य रामस्याक्लिष्टकर्मणः हनुमान् शत्रुसैन्यानां निहन्तार्मारुतात्मजः नारावण सहस्रं मे युद्धे प्रतिबलं भवेत् शिलाभिस्तु प्रहर्ता पादपैश्च सहस्रशः अर्दयित्वा पुरी लंकां विवाद्य च मैथिलीं समृद्धार्थो गमिष्यामि विपतां सर्वरक्षसाम्। जयते बिलो रामो लक्ष्मणश्च महाबलः राजा जयति सुग्रीवो राघवेणाभिपालितः दासोऽहं कौसलेन्द्रस्य रामस्याक्लिष्टकर्मणः हनुमान् शत्रुसैन्यानां निहन्तार्मारुतात्मजः नारावण सहस्रं मे युद्धे प्रतिबलं भवेत् शिलाभिस्तु प्रहर्ता पादपैश्च सहस्रशः अर्दयित्वा पुरी लंकां विवाद्य च मैथिलीं समृद्धार्थो गमिष्यामि विपतां सर्वरक्षसाम्। जयते बिलो रामो लक्ष्मणश्च महाबलः राजा जयति सुग्रीवो राघवेणाभिपालितः दासोऽहं कौसलेन्द्रस्य रामस्याक्लिष्टकर्मणः हनुमान् शत्रुसैन्यानां निहन्तार्मारुतात्मजः नारावण सहस्रं मे युद्धे प्रतिबलं भवेत् शिलाभिस्तु प्रहर्ता पादपैश्च सहस्रशः अर्दयित्वा पुरी लंकां विवाद्य च मैथिलीं समृद्धार्थो गमिष्यामि विपतां सर्वरक्षसाम्। जयते बिलो रामो लक्ष्मणश्च महाबलः राजा जयति सुग्रीवो राघवेणाभिपालितः दासोऽहं कौसलेन्द्रस्य रामस्याक्लिष्टकर्मणः हनुमान् शत्रुसैन्यानां निहन्तार्मारुतात्मजः नारावण सहस्रं मे युद्धे प्रतिबलं भवेत् शिलाभिस्तु प्रहर्ता पादपैश्च सहस्रशः अर्दयित्वा पुरी लंकां विवाद्य च मैथिलीं समृद्धार्थो गमिष्यामि विपतां सर्वरक्षसाम्। जयते बिलो रामो लक्ष्मणश्च महाबलः राजा जयति सुग्रीवो राघवेणाभिपालितः दासोऽहं कौसलेन्द्रस्य रामस्याक्लिष्टकर्मणः हनुमान् शत्रुसैन्यानां निहन्तार्मारुतात्मजः नारावण सहस्रं मे युद्धे प्रतिबलं भवेत् शिलाभिस्तु प्रहर्ता पादपैश्च सहस्रशः अर्दयित्वा पुरी लंकां विवाद्य च मैथिलीं समृद्धार्थो गमिष्यामि विपतां सर्वरक्षसाम्। जयते बिलो रामो लक्ष्मणश्च महाबलः राजा जयति सुग्रीवो राघवेणाभिपालितः दासोऽहं कौसलेन्द्रस्य रामस्याक्लिष्टकर्मणः हनुमान् शत्रुसैन्यानां निहन्तार्मारुतात्मजः नारावण सहस्रं मे युद्धे प्रतिबलं भवेत् शिलाभिस्तु प्रहर्ता पादपैश्च सहस्रशः अर्दयित्वा पुरी लंकां विवाद्य च मैथिलीं समृद्धार्थो गमिष्यामि विपतां सर्वरक्षसाम्। जयते बिलो रामो लक्ष्मणश्च महाबलः राजा जयति सुग्रीवो राघवेणाभिपालितः दासोऽहं कौसलेन्द्रस्य रामस्याक्लिष्टकर्मणः हनुमान् शत्रुसैन्यानां निहन्तार्मारुतात्मजः नारावण सहस्रं मे युद्धे प्रतिबलं भवेत् शिलाभिस्तु प्रहर्ता पादपैश्च सहस्रशः अर्दयित्वा पुरी लंकां विवाद्य च मैथिलीं समृद्धार्थो गमिष्यामि विपतां सर्वरक्षसाम्।
जयते बलो रामो लक्ष्मणश्च महाबलः राजा जयति सुग्रीवो राघवेणा विपालितः दासोऽहं कौसलेन्द्रस्य रामस्याक्लिष्टकर्मणः हनुमान् शत्रुसैन्यानां निहन्तार्मारुतात्मजः नारावण सहस्रं मे युद्धे प्रतिबलं भवेत् शिलाभिस्तु पादपैश्च सहस्रशः अर्दयित्वा पुरी लंकां विवाद्य च मैथिलीं समृतार्थो गमिष्यामि विपतां सर्वरक्षसाम्। जयते बलो रामो लक्ष्मणश्च महाबलः राजा जयति सुग्रीवो राघवेणा विपालितः दासोऽहं कौसलेन्द्रस्य रामस्याक्लिष्टकर्मणः हनुमान् शत्रुसैन्यानां निहन्तार्मारुतात्मजः नारावण सहस्रं मे युद्धे प्रतिबलं भवेत् शिलाभिस्तु पादपैश्च सहस्रशः अर्दयित्वा पुरी लंकां विवाद्य च मैथिलीं समृतार्थो गमिष्यामि विपतां सर्वरक्षसाम्। जयते बलो रामो लक्ष्मणश्च महाबलः राजा जयति सुग्रीवो राघवेणा विपालितः दासोऽहं कौसलेन्द्रस्य रामस्याक्लिष्टकर्मणः हनुमान् शत्रुसैन्यानां निहन्तार्मारुतात्मजः नारावण सहस्रं मे युद्धे प्रतिबलं भवेत् शिलाभिस्तु पादपैश्च सहस्रशः अर्दयित्वा पुरी लंकां विवाद्य च मैथिलीं समृतार्थो गमिष्यामि विपतां सर्वरक्षसाम्। जयते बलो रामो लक्ष्मणश्च महाबलः राजा जयति सुग्रीवो राघवेणा विपालितः दासोऽहं कौसलेन्द्रस्य रामस्याक्लिष्टकर्मणः हनुमान् शत्रुसैन्यानां निहन्तार्मारुतात्मजः नारावण सहस्रं मे युद्धे प्रतिबलं भवेत् शिलाभिस्तु पादपैश्च सहस्रशः अर्दयित्वा पुरी लंकां विवाद्य च मैथिलीं समृतार्थो गमिष्यामि विपतां सर्वरक्षसाम्। जयते बलो रामो लक्ष्मणश्च महाबलः राजा जयति सुग्रीवो राघवेणा विपालितः दासोऽहं कौसलेन्द्रस्य रामस्याक्लिष्टकर्मणः हनुमान् शत्रुसैन्यानां निहन्तार्मारुतात्मजः नारावण सहस्रं मे युद्धे प्रतिबलं भवेत् शिलाभिस्तु पादपैश्च सहस्रशः अर्दयित्वा पुरी लंकां विवाद्य च मैथिलीं समृतार्थो गमिष्यामि विपतां सर्वरक्षसाम्। जयते बलो रामो लक्ष्मणश्च महाबलः राजा जयति सुग्रीवो राघवेणा विपालितः दासोऽहं कौसलेन्द्रस्य रामस्याक्लिष्टकर्मणः हनुमान् शत्रुसैन्यानां निहन्तार्मारुतात्मजः नारावण सहस्रं मे युद्धे प्रतिबलं भवेत् शिलाभिस्तु पादपैश्च सहस्रशः अर्दयित्वा पुरी लंकां विवाद्य च मैथिलीं समृतार्थो गमिष्यामि विपतां सर्वरक्षसाम्। जयते बलो रामो लक्ष्मणश्च महाबलः राजा जयति सुग्रीवो राघवेणा विपालितः दासोऽहं कौसलेन्द्रस्य रामस्याक्लिष्टकर्मणः हनुमान् शत्रुसैन्यानां निहन्तार्मारुतात्मजः नारावण सहस्रं मे युद्धे प्रतिबलं भवेत् शिलाभिस्तु पादपैश्च सहस्रशः अर्दयित्वा पुरी लंकां विवाद्य च मैथिलीं समृतार्थो गमिष्यामि विपतां सर्वरक्षसाम्। जयते बलो रामो लक्ष्मणश्च महाबलः राजा जयति सुग्रीवो राघवेणा विपालितः
दासोऽहं कौसलेन्द्रस्य रामस्याक्लिष्टकर्मणः हनुमान् शत्रुसैन्यानां निहन्तार्मारुतात्मजः नारावण सहस्रं मे युद्धे प्रतिबलं भवेत् शिलाभिस्तु प्रहर्ता पादपैश्च सहस्रशः अर्दयित्वा पुरी लंकां विवाद्य च मैथिलीं समृद्धार्थो गमिष्यामि विपतां सर्वरक्षसाम्। जयते तीव्रो रामो लक्ष्मणश्च महाबलः राजा जयति सुग्रीवो राघवेणाभिपालितः दासोऽहं कौसलेन्द्रस्य रामस्याक्लिष्टकर्मणः हनुमान् शत्रुसैन्यानां निहन्तार्मारुतात्मजः नारावण सहस्रं मे युद्धे प्रतिबलं भवेत् शिलाभिस्तु प्रहर्ता पादपैश्च सहस्रशः अर्दयित्वा पुरी लंकां विवाद्य च मैथिलीं समृद्धार्थो गमिष्यामि विपतां सर्वरक्षसाम्। जयते तीव्रो रामो लक्ष्मणश्च महाबलः राजा जयति सुग्रीवो राघवेणाभिपालितः दासोऽहं कौसलेन्द्रस्य रामस्याक्लिष्टकर्मणः हनुमान् शत्रुसैन्यानां निहन्तार्मारुतात्मजः नारावण सहस्रं मे युद्धे प्रतिबलं भवेत् शिलाभिस्तु प्रहर्ता पादपैश्च सहस्रशः अर्दयित्वा पुरी लंकां विवाद्य च मैथिलीं समृद्धार्थो गमिष्यामि विपतां सर्वरक्षसाम्। जयते तीव्रो रामो लक्ष्मणश्च महाबलः राजा जयति सुग्रीवो राघवेणाभिपालितः दासोऽहं कौसलेन्द्रस्य रामस्याक्लिष्टकर्मणः हनुमान् शत्रुसैन्यानां निहन्तार्मारुतात्मजः नारावण सहस्रं मे युद्धे प्रतिबलं भवेत् शिलाभिस्तु प्रहर्ता पादपैश्च सहस्रशः अर्दयित्वा पुरी लंकां विवाद्य च मैथिलीं समृद्धार्थो गमिष्यामि विपतां सर्वरक्षसाम्। जयते तीव्रो रामो लक्ष्मणश्च महाबलः राजा जयति सुग्रीवो राघवेणाभिपालितः दासोऽहं कौसलेन्द्रस्य रामस्याक्लिष्टकर्मणः हनुमान् शत्रुसैन्यानां निहन्तार्मारुतात्मजः नारावण सहस्रं मे युद्धे प्रतिबलं भवेत् शिलाभिस्तु प्रहर्ता पादपैश्च सहस्रशः अर्दयित्वा पुरी लंकां विवाद्य च मैथिलीं समृद्धार्थो गमिष्यामि विपतां सर्वरक्षसाम्। जयते तीव्रो रामो लक्ष्मणश्च महाबलः राजा जयति सुग्रीवो राघवेणाभिपालितः दासोऽहं कौसलेन्द्रस्य रामस्याक्लिष्टकर्मणः हनुमान् शत्रुसैन्यानां निहन्तार्मारुतात्मजः नारावण सहस्रं मे युद्धे प्रतिबलं भवेत् शिलाभिस्तु प्रहर्ता पादपैश्च सहस्रशः अर्दयित्वा पुरी लंकां विवाद्य च मैथिलीं समृद्धार्थो गमिष्यामि विपतां सर्वरक्षसाम्। जयते तीव्रो रामो लक्ष्मणश्च महाबलः राजा जयति सुग्रीवो राघवेणाभिपालितः दासोऽहं कौसलेन्द्रस्य रामस्याक्लिष्टकर्मणः हनुमान् शत्रुसैन्यानां निहन्तार्मारुतात्मजः नारावण सहस्रं मे युद्धे प्रतिबलं भवेत् शिलाभिस्तु प्रहर्ता पादपैश्च सहस्रशः अर्दयित्वा पुरी लंकां विवाद्य च मैथिलीं समृद्धार्थो गमिष्यामि विपतां सर्वरक्षसाम्। जयते तीव्रो रामो लक्ष्मणश्च महाबलः राजा जयति सुग्रीवो राघवेणाभिपालितः
दासोऽहं कौसलेन्द्रस्य रामस्याक्लिष्टकर्मणः हनुमान् शत्रुसैन्यानां निहन्तार्मारुतात्मजः नारावण सहस्रं मे युद्धे प्रतिबलं भवेत् शिलाभिस्तुप्रहर्ता पादपैश्च सहस्रशः अर्दयित्वा पुरी लंकां विवाद्य च मैथिलीं समृद्धार्थो गमिष्यामि विपदां सर्वरक्षसाम्। जयते बिलो रामो लक्ष्मणश्च महाबलः राजा जयति सुग्रीवो राघवेणाभिपालितः दासोऽहं कौसलेन्द्रस्य रामस्याक्लिष्टकर्मणः हनुमान् शत्रुसैन्यानां निहन्तार्मारुतात्मजः नारावण सहस्रं मे युद्धे प्रतिबलं भवेत् शिलाभिस्तुप्रहर्ता पादपैश्च सहस्रशः अर्दयित्वा पुरी लंकां विवाद्य च मैथिलीं समृद्धार्थो गमिष्यामि विपदां सर्वरक्षसाम्। जयते बिलो रामो लक्ष्मणश्च महाबलः राजा जयति सुग्रीवो राघवेणाभिपालितः दासोऽहं कौसलेन्द्रस्य रामस्याक्लिष्टकर्मणः हनुमान् शत्रुसैन्यानां निहन्तार्मारुतात्मजः नारावण सहस्रं मे युद्धे प्रतिबलं भवेत् शिलाभिस्तुप्रहर्ता पादपैश्च सहस्रशः अर्दयित्वा पुरी लंकां विवाद्य च मैथिलीं समृद्धार्थो गमिष्यामि विपदां सर्वरक्षसाम्। जयते बिलो रामो लक्ष्मणश्च महाबलः राजा जयति सुग्रीवो राघवेणाभिपालितः दासोऽहं कौसलेन्द्रस्य रामस्याक्लिष्टकर्मणः हनुमान् शत्रुसैन्यानां निहन्तार्मारुतात्मजः नारावण सहस्रं मे युद्धे प्रतिबलं भवेत् शिलाभिस्तुप्रहर्ता पादपैश्च सहस्रशः अर्दयित्वा पुरी लंकां विवाद्य च मैथिलीं समृद्धार्थो गमिष्यामि विपदां सर्वरक्षसाम्। जयते बिलो रामो लक्ष्मणश्च महाबलः राजा जयति सुग्रीवो राघवेणाभिपालितः दासोऽहं कौसलेन्द्रस्य रामस्याक्लिष्टकर्मणः हनुमान् शत्रुसैन्यानां निहन्तार्मारुतात्मजः नारावण सहस्रं मे युद्धे प्रतिबलं भवेत् शिलाभिस्तुप्रहर्ता पादपैश्च सहस्रशः अर्दयित्वा पुरी लंकां विवाद्य च मैथिलीं समृद्धार्थो गमिष्यामि विपदां सर्वरक्षसाम्। जयते बिलो रामो लक्ष्मणश्च महाबलः राजा जयति सुग्रीवो राघवेणाभिपालितः दासोऽहं कौसलेन्द्रस्य रामस्याक्लिष्टकर्मणः हनुमान् शत्रुसैन्यानां निहन्तार्मारुतात्मजः नारावण सहस्रं मे युद्धे प्रतिबलं भवेत् शिलाभिस्तुप्रहर्ता पादपैश्च सहस्रशः अर्दयित्वा पुरी लंकां विवाद्य च मैथिलीं समृद्धार्थो गमिष्यामि विपदां सर्वरक्षसाम्। जयते बिलो रामो लक्ष्मणश्च महाबलः राजा जयति सुग्रीवो राघवेणाभिपालितः दासोऽहं कौसलेन्द्रस्य रामस्याक्लिष्टकर्मणः हनुमान् शत्रुसैन्यानां निहन्तार्मारुतात्मजः नारावण सहस्रं मे युद्धे प्रतिबलं भवेत् शिलाभिस्तुप्रहर्ता पादपैश्च सहस्रशः अर्दयित्वा पुरी लंकां विवाद्य च मैथिलीं समृद्धार्थो गमिष्यामि विपदां सर्वरक्षसाम्। जयते बिलो रामो लक्ष्मणश्च महाबलः राजा जयति सुग्रीवो राघवेणाभिपालितः
दासोऽहं कौसलेन्द्रस्य रामस्याक्लिष्टकर्मणा हनुमान् शत्रुसैन्यानां निहन्तार्मारुतात्मजा नारावण सहस्रं मे युद्धे प्रतिबलं भवेत् शिलाभिस्तुप्रहर्ता पादपैश्च सहस्रश अर्दयित्वा पुरी लङ्कां विवाद्य च मैथिलीं समृद्धार्थो गमिष्यामि विपतां सर्वरक्षसाम्। जयते बलो रामो लक्ष्मणश्च महाबलः राजा जयति सुग्रीवो राघवेणाभिपालितः दासोऽहं कौसलेन्द्रस्य रामस्याक्लिष्टकर्मणा हनुमान् शत्रुसैन्यानां निहन्तार्मारुतात्मजा नारावण सहस्रं मे युद्धे प्रतिबलं भवेत् शिलाभिस्तुप्रहर्ता पादपैश्च सहस्रश अर्दयित्वा पुरी लङ्कां विवाद्य च मैथिलीं समृद्धार्थो गमिष्यामि विपतां सर्वरक्षसाम्। जयते बलो रामो लक्ष्मणश्च महाबलः राजा जयति सुग्रीवो राघवेणाभिपालितः दासोऽहं कौसलेन्द्रस्य रामस्याक्लिष्टकर्मणा हनुमान् शत्रुसैन्यानां निहन्तार्मारुतात्मजा नारावण सहस्रं मे युद्धे प्रतिबलं भवेत् शिलाभिस्तुप्रहर्ता पादपैश्च सहस्रश अर्दयित्वा पुरी लङ्कां विवाद्य च मैथिलीं समृद्धार्थो गमिष्यामि विपतां सर्वरक्षसाम्। जयते बलो रामो लक्ष्मणश्च महाबलः राजा जयति सुग्रीवो राघवेणाभिपालितः दासोऽहं कौसलेन्द्रस्य रामस्याक्लिष्टकर्मणा हनुमान् शत्रुसैन्यानां निहन्तार्मारुतात्मजा नारावण सहस्रं मे युद्धे प्रतिबलं भवेत् शिलाभिस्तुप्रहर्ता पादपैश्च सहस्रश अर्दयित्वा पुरी लङ्कां विवाद्य च मैथिलीं समृद्धार्थो गमिष्यामि विपतां सर्वरक्षसाम्। जयते बलो रामो लक्ष्मणश्च महाबलः राजा जयति सुग्रीवो राघवेणाभिपालितः दासोऽहं कौसलेन्द्रस्य रामस्याक्लिष्टकर्मणा हनुमान् शत्रुसैन्यानां निहन्तार्मारुतात्मजा नारावण सहस्रं मे युद्धे प्रतिबलं भवेत् शिलाभिस्तुप्रहर्ता पादपैश्च सहस्रश अर्दयित्वा पुरी लङ्कां विवाद्य च मैथिलीं समृद्धार्थो गमिष्यामि विपतां सर्वरक्षसाम्। जयते बलो रामो लक्ष्मणश्च महाबलः राजा जयति सुग्रीवो राघवेणाभिपालितः दासोऽहं कौसलेन्द्रस्य रामस्याक्लिष्टकर्मणा हनुमान् शत्रुसैन्यानां निहन्तार्मारुतात्मजा नारावण सहस्रं मे युद्धे प्रतिबलं भवेत् शिलाभिस्तुप्रहर्ता पादपैश्च सहस्रश अर्दयित्वा पुरी लङ्कां विवाद्य च मैथिलीं समृद्धार्थो गमिष्यामि विपतां सर्वरक्षसाम्। जयते बलो रामो लक्ष्मणश्च महाबलः राजा जयति सुग्रीवो राघवेणाभिपालितः दासोऽहं कौसलेन्द्रस्य रामस्याक्लिष्टकर्मणा हनुमान् शत्रुसैन्यानां निहन्तार्मारुतात्मजा नारावण सहस्रं मे युद्धे प्रतिबलं भवेत् शिलाभिस्तुप्रहर्ता पादपैश्च सहस्रश अर्दयित्वा पुरी लङ्कां विवाद्य च मैथिलीं समृद्धार्थो गमिष्यामि विपतां सर्वरक्षसाम्। जयते बलो रामो लक्ष्मणश्च महाबलः राजा जयति सुग्रीवो राघवेणाभिपालितः
दासोऽहं कौसलेन्द्रस्य रामस्याक्लिष्टकर्मणः हनुमान् शत्रुसैन्यानां निहन्तार्मारुतात्मजः नारावण सहस्रं मे युद्धे प्रतिबलं भवेत् शिलाभिस्तुप्रहर्ता पादपैश्च सहस्रशः अर्दयित्वा पुरीलङ्कां विवाद्य च मैथिलीं समृतार्थो गमिष्यामि विपतां सर्वरक्षसाम्। जयते बिलो रामो लक्ष्मणश्च महाबलः राजा जयति सुग्रीवो राघवेणाभिपालितः दासोऽहं कौसलेन्द्रस्य रामस्याक्लिष्टकर्मणः हनुमान् शत्रुसैन्यानां निहन्तार्मारुतात्मजः नारावण सहस्रं मे युद्धे प्रतिबलं भवेत् शिलाभिस्तुप्रहर्ता पादपैश्च सहस्रशः अर्दयित्वा पुरीलङ्कां विवाद्य च मैथिलीं समृतार्थो गमिष्यामि विपतां सर्वरक्षसाम्। जयते बिलो रामो लक्ष्मणश्च महाबलः राजा जयति सुग्रीवो राघवेणाभिपालितः दासोऽहं कौसलेन्द्रस्य रामस्याक्लिष्टकर्मणः हनुमान् शत्रुसैन्यानां निहन्तार्मारुतात्मजः नारावण सहस्रं मे युद्धे प्रतिबलं भवेत् शिलाभिस्तुप्रहर्ता पादपैश्च सहस्रशः अर्दयित्वा पुरीलङ्कां विवाद्य च मैथिलीं समृतार्थो गमिष्यामि विपतां सर्वरक्षसाम्। जयते बिलो रामो लक्ष्मणश्च महाबलः राजा जयति सुग्रीवो राघवेणाभिपालितः दासोऽहं कौसलेन्द्रस्य रामस्याक्लिष्टकर्मणः हनुमान् शत्रुसैन्यानां निहन्तार्मारुतात्मजः नारावण सहस्रं मे युद्धे प्रतिबलं भवेत् शिलाभिस्तुप्रहर्ता पादपैश्च सहस्रशः अर्दयित्वा पुरीलङ्कां विवाद्य च मैथिलीं समृतार्थो गमिष्यामि विपतां सर्वरक्षसाम्। जयते बिलो रामो लक्ष्मणश्च महाबलः राजा जयति सुग्रीवो राघवेणाभिपालितः दासोऽहं कौसलेन्द्रस्य रामस्याक्लिष्टकर्मणः हनुमान् शत्रुसैन्यानां निहन्तार्मारुतात्मजः नारावण सहस्रं मे युद्धे प्रतिबलं भवेत् शिलाभिस्तुप्रहर्ता पादपैश्च सहस्रशः अर्दयित्वा पुरीलङ्कां विवाद्य च मैथिलीं समृतार्थो गमिष्यामि विपतां सर्वरक्षसाम्। जयते बिलो रामो लक्ष्मणश्च महाबलः राजा जयति सुग्रीवो राघवेणाभिपालितः दासोऽहं कौसलेन्द्रस्य रामस्याक्लिष्टकर्मणः हनुमान् शत्रुसैन्यानां निहन्तार्मारुतात्मजः नारावण सहस्रं मे युद्धे प्रतिबलं भवेत् शिलाभिस्तुप्रहर्ता पादपैश्च सहस्रशः अर्दयित्वा पुरीलङ्कां विवाद्य च मैथिलीं समृतार्थो गमिष्यामि विपतां सर्वरक्षसाम्। जयते बिलो रामो लक्ष्मणश्च महाबलः राजा जयति सुग्रीवो राघवेणाभिपालितः दासोऽहं कौसलेन्द्रस्य रामस्याक्लिष्टकर्मणः हनुमान् शत्रुसैन्यानां निहन्तार्मारुतात्मजः नारावण सहस्रं मे युद्धे प्रतिबलं भवेत् शिलाभिस्तुप्रहर्ता पादपैश्च सहस्रशः अर्दयित्वा पुरीलङ्कां विवाद्य च मैथिलीं समृतार्थो गमिष्यामि विपतां सर्वरक्षसाम्। जयते बिलो रामो लक्ष्मणश्च महाबलः राजा जयति सुग्रीवो राघवेणाभिपालितः दासोऽहं कौसलेन्द्रस्य रामस्याक्लिष्टकर्मणः हनुमान् शत्रुसैन्यानां निहन्तार्मारुतात्मजः
नारावण सहस्रम मे युधे प्रतिबलं भवेत् शिलाभिस्तु प्रहर्ता पादपैश्च सहस्रश अर्दयित्वा पुरी लंकां विवाद्य च मैथिलीं समृतार्थो गमिष्यामि विपतां सर्वरक्षसाम्। जयते तीव्रो रामो लक्ष्मणश्च महाबलः राजा जयति सुग्रीवो राघवेणाभिपालितः दासोऽहं कौसलेन्द्रस्य रामस्याक्लिष्टकर्मणः हनुमान् शत्रुसैन्यानां निहन्तार्मारुतात्मजः नारावण सहस्रं मे युधे प्रतिबलं भवेत् शिलाभिस्तु प्रहर्ता पादपैश्च सहस्रश अर्दयित्वा पुरी लंकां विवाद्य च मैथिलीं समृतार्थो गमिष्यामि विपतां सर्वरक्षसाम्। जयते तीव्रो रामो लक्ष्मणश्च महाबलः राजा जयति सुग्रीवो राघवेणाभिपालितः दासोऽहं कौसलेन्द्रस्य रामस्याक्लिष्टकर्मणः हनुमान् शत्रुसैन्यानां निहन्तार्मारुतात्मजः नारावण सहस्रं मे युधे प्रतिबलं भवेत् शिलाभिस्तु प्रहर्ता पादपैश्च सहस्रश अर्दयित्वा पुरी लंकां विवाद्य च मैथिलीं समृतार्थो गमिष्यामि विपतां सर्वरक्षसाम्। जयते तीव्रो रामो लक्ष्मणश्च महाबलः राजा जयति सुग्रीवो राघवेणाभिपालितः दासोऽहं कौसलेन्द्रस्य रामस्याक्लिष्टकर्मणः हनुमान् शत्रुसैन्यानां निहन्तार्मारुतात्मजः नारावण सहस्रं मे युधे प्रतिबलं भवेत् शिलाभिस्तु प्रहर्ता पादपैश्च सहस्रश अर्दयित्वा पुरी लंकां विवाद्य च मैथिलीं समृतार्थो गमिष्यामि विपतां सर्वरक्षसाम्। जयते तीव्रो रामो लक्ष्मणश्च महाबलः राजा जयति सुग्रीवो राघवेणाभिपालितः दासोऽहं कौसलेन्द्रस्य रामस्याक्लिष्टकर्मणः हनुमान् शत्रुसैन्यानां निहन्तार्मारुतात्मजः नारावण सहस्रं मे युधे प्रतिबलं भवेत् शिलाभिस्तु प्रहर्ता पादपैश्च सहस्रश अर्दयित्वा पुरी लंकां विवाद्य च मैथिलीं समृतार्थो गमिष्यामि विपतां सर्वरक्षसाम्। जयते तीव्रो रामो लक्ष्मणश्च महाबलः राजा जयति सुग्रीवो राघवेणाभिपालितः दासोऽहं कौसलेन्द्रस्य रामस्याक्लिष्टकर्मणः हनुमान् शत्रुसैन्यानां निहन्तार्मारुतात्मजः नारावण सहस्रं मे युधे प्रतिबलं भवेत् शिलाभिस्तु प्रहर्ता पादपैश्च सहस्रश अर्दयित्वा पुरी लंकां विवाद्य च मैथिलीं समृतार्थो गमिष्यामि विपतां सर्वरक्षसाम्। जयते तीव्रो रामो लक्ष्मणश्च महाबलः राजा जयति सुग्रीवो राघवेणाभिपालितः दासोऽहं कौसलेन्द्रस्य रामस्याक्लिष्टकर्मणः हनुमान् शत्रुसैन्यानां निहन्तार्मारुतात्मजः नारावण सहस्रं मे युधे प्रतिबलं भवेत् शिलाभिस्तु प्रहर्ता पादपैश्च सहस्रश अर्दयित्वा पुरी लंकां विवाद्य च मैथिलीं समृतार्थो गमिष्यामि विपतां सर्वरक्षसाम्। जयते तीव्रो रामो लक्ष्मणश्च महाबलः राजा जयति सुग्रीवो राघवेणाभिपालितः दासोऽहं कौसलेन्द्रस्य रामस्याक्लिष्टकर्मणः हनुमान् शत्रुसैन्यानां निहन्तार्मारुतात्मजः नारावण सहस्रं मे युधे प्रतिबलं भवेत् शिलाभिस्तु प्रहर्ता पादपैश्च सहस्रश
अर्दित्वा पुरी लंकां विवाद्य च मैथिलीं समृतार्थो गमिष्यामि विपतां सर्वरक्षसाम्। जयते बिलो रामो लक्ष्मणश्च महाबलः राजा जयति सुग्रीवो राघवेणाभिपालितः दासोऽहं कौसलेन्द्रस्य रामस्याक्लिष्टकर्मणः हनुमान् शत्रुसैन्यानां निहन्तार्मारुतात्मजः नारावण सहस्रं मे युद्धे प्रतिबलं भवेत् शिलाभिस्तुप्रहर्ता पादपैश्च सहस्रशः अर्दित्वा पुरी लंकां विवाद्य च मैथिलीं समृतार्थो गमिष्यामि विपतां सर्वरक्षसाम्। जयते बिलो रामो लक्ष्मणश्च महाबलः राजा जयति सुग्रीवो राघवेणाभिपालितः दासोऽहं कौसलेन्द्रस्य रामस्याक्लिष्टकर्मणः हनुमान् शत्रुसैन्यानां निहन्तार्मारुतात्मजः नारावण सहस्रं मे युद्धे प्रतिबलं भवेत् शिलाभिस्तुप्रहर्ता पादपैश्च सहस्रशः अर्दित्वा पुरी लंकां विवाद्य च मैथिलीं समृतार्थो गमिष्यामि विपतां सर्वरक्षसाम्। जयते बिलो रामो लक्ष्मणश्च महाबलः राजा जयति सुग्रीवो राघवेणाभिपालितः दासोऽहं कौसलेन्द्रस्य रामस्याक्लिष्टकर्मणः हनुमान् शत्रुसैन्यानां निहन्तार्मारुतात्मजः नारावण सहस्रं मे युद्धे प्रतिबलं भवेत् शिलाभिस्तुप्रहर्ता पादपैश्च सहस्रशः अर्दित्वा पुरी लंकां विवाद्य च मैथिलीं समृतार्थो गमिष्यामि विपतां सर्वरक्षसाम्। जयते बिलो रामो लक्ष्मणश्च महाबलः राजा जयति सुग्रीवो राघवेणाभिपालितः दासोऽहं कौसलेन्द्रस्य रामस्याक्लिष्टकर्मणः हनुमान् शत्रुसैन्यानां निहन्तार्मारुतात्मजः नारावण सहस्रं मे युद्धे प्रतिबलं भवेत् शिलाभिस्तुप्रहर्ता पादपैश्च सहस्रशः अर्दित्वा पुरी लंकां विवाद्य च मैथिलीं समृतार्थो गमिष्यामि विपतां सर्वरक्षसाम्। जयते बिलो रामो लक्ष्मणश्च महाबलः राजा जयति सुग्रीवो राघवेणाभिपालितः दासोऽहं कौसलेन्द्रस्य रामस्याक्लिष्टकर्मणः हनुमान् शत्रुसैन्यानां निहन्तार्मारुतात्मजः नारावण सहस्रं मे युद्धे प्रतिबलं भवेत् शिलाभिस्तुप्रहर्ता पादपैश्च सहस्रशः अर्दित्वा पुरी लंकां विवाद्य च मैथिलीं समृतार्थो गमिष्यामि विपतां सर्वरक्षसाम्। जयते बिलो रामो लक्ष्मणश्च महाबलः राजा जयति सुग्रीवो राघवेणाभिपालितः दासोऽहं कौसलेन्द्रस्य रामस्याक्लिष्टकर्मणः हनुमान् शत्रुसैन्यानां निहन्तार्मारुतात्मजः नारावण सहस्रं मे युद्धे प्रतिबलं भवेत् शिलाभिस्तुप्रहर्ता पादपैश्च सहस्रशः अर्दित्वा पुरी लंकां विवाद्य च मैथिलीं समृतार्थो गमिष्यामि विपतां सर्वरक्षसाम्। जयते बिलो रामो लक्ष्मणश्च महाबलः राजा जयति सुग्रीवो राघवेणाभिपालितः दासोऽहं कौसलेन्द्रस्य रामस्याक्लिष्टकर्मणः हनुमान् शत्रुसैन्यानां निहन्तार्मारुतात्मजः नारावण सहस्रं मे युद्धे प्रतिबलं भवेत् शिलाभिस्तुप्रहर्ता पादपैश्च सहस्रशः अर्दित्वा पुरी लंकां विवाद्य च मैथिलीं
समृद्धार्थो गमिष्यामि विपतां सर्वरक्षसाम्। जयते बोलो रामो लक्ष्मणश्च महाबलः राजा जयति सुग्रीवो राघवेणाभिपालितः दासोऽहं कौसलेन्द्रस्य रामस्याक्लिष्टकर्मणः हनुमान् शत्रुसैन्यानां निहन्तार्मारुतात्मजः नारावण सहस्रं मे युद्धे प्रतिबलं भवेत् शिलाभिस्तुप्रहर्ता पादपैश्च सहस्रशः अर्दयित्वा पुरी लंकां विवाद्य च मैथिलीं समृद्धार्थो गमिष्यामि विपतां सर्वरक्षसाम्। जयते बोलो रामो लक्ष्मणश्च महाबलः राजा जयति सुग्रीवो राघवेणाभिपालितः दासोऽहं कौसलेन्द्रस्य रामस्याक्लिष्टकर्मणः हनुमान् शत्रुसैन्यानां निहन्तार्मारुतात्मजः नारावण सहस्रं मे युद्धे प्रतिबलं भवेत् शिलाभिस्तुप्रहर्ता पादपैश्च सहस्रशः अर्दयित्वा पुरी लंकां विवाद्य च मैथिलीं समृद्धार्थो गमिष्यामि विपतां सर्वरक्षसाम्। जयते बोलो रामो लक्ष्मणश्च महाबलः राजा जयति सुग्रीवो राघवेणाभिपालितः दासोऽहं कौसलेन्द्रस्य रामस्याक्लिष्टकर्मणः हनुमान् शत्रुसैन्यानां निहन्तार्मारुतात्मजः नारावण सहस्रं मे युद्धे प्रतिबलं भवेत् शिलाभिस्तुप्रहर्ता पादपैश्च सहस्रशः अर्दयित्वा पुरी लंकां विवाद्य च मैथिलीं समृद्धार्थो गमिष्यामि विपतां सर्वरक्षसाम्। जयते बोलो रामो लक्ष्मणश्च महाबलः राजा जयति सुग्रीवो राघवेणाभिपालितः दासोऽहं कौसलेन्द्रस्य रामस्याक्लिष्टकर्मणः हनुमान् शत्रुसैन्यानां निहन्तार्मारुतात्मजः नारावण सहस्रं मे युद्धे प्रतिबलं भवेत् शिलाभिस्तुप्रहर्ता पादपैश्च सहस्रशः अर्दयित्वा पुरी लंकां विवाद्य च मैथिलीं समृद्धार्थो गमिष्यामि विपतां सर्वरक्षसाम्। जयते बोलो रामो लक्ष्मणश्च महाबलः राजा जयति सुग्रीवो राघवेणाभिपालितः दासोऽहं कौसलेन्द्रस्य रामस्याक्लिष्टकर्मणः हनुमान् शत्रुसैन्यानां निहन्तार्मारुतात्मजः नारावण सहस्रं मे युद्धे प्रतिबलं भवेत् शिलाभिस्तुप्रहर्ता पादपैश्च सहस्रशः अर्दयित्वा पुरी लंकां विवाद्य च मैथिलीं समृद्धार्थो गमिष्यामि विपतां सर्वरक्षसाम्। जयते बोलो रामो लक्ष्मणश्च महाबलः राजा जयति सुग्रीवो राघवेणाभिपालितः दासोऽहं कौसलेन्द्रस्य रामस्याक्लिष्टकर्मणः हनुमान् शत्रुसैन्यानां निहन्तार्मारुतात्मजः नारावण सहस्रं मे युद्धे प्रतिबलं भवेत् शिलाभिस्तुप्रहर्ता पादपैश्च सहस्रशः अर्दयित्वा पुरी लंकां विवाद्य च मैथिलीं समृद्धार्थो गमिष्यामि विपतां सर्वरक्षसाम्। जयते बोलो रामो लक्ष्मणश्च महाबलः राजा जयति सुग्रीवो राघवेणाभिपालितः दासोऽहं कौसलेन्द्रस्य रामस्याक्लिष्टकर्मणः हनुमान् शत्रुसैन्यानां निहन्तार्मारुतात्मजः नारावण सहस्रं मे युद्धे प्रतिबलं भवेत् शिलाभिस्तुप्रहर्ता पादपैश्च सहस्रशः अर्दयित्वा पुरी लंकां विवाद्य च मैथिलीं समृद्धार्थो गमिष्यामि विपतां सर्वरक्षसाम्।
जयते बिलो रामो लक्ष्मणश्च महाबलः राजा जयति सुग्रीवो राघवेणा विपालितः दासोऽहं कौसलेन्द्रस्य रामस्याक्लिष्टकर्मणः हनुमान् शत्रुसैन्यानां निहन्तार्मारुतात्मजः नारावण सहस्रं मे युद्धे प्रतिबलं भवेत् शिलाभिस्तु पादपैश्च सहस्रशः अर्दयित्वा पुरीलङ्कां विवाद्य च मैथिलीं समृद्धार्थो गमिष्यामि विपतां सर्वरक्षसाम्। जयते बिलो रामो लक्ष्मणश्च महाबलः राजा जयति सुग्रीवो राघवेणा विपालितः दासोऽहं कौसलेन्द्रस्य रामस्याक्लिष्टकर्मणः हनुमान् शत्रुसैन्यानां निहन्तार्मारुतात्मजः नारावण सहस्रं मे युद्धे प्रतिबलं भवेत् शिलाभिस्तु पादपैश्च सहस्रशः अर्दयित्वा पुरीलङ्कां विवाद्य च मैथिलीं समृद्धार्थो गमिष्यामि विपतां सर्वरक्षसाम्। जयते बिलो रामो लक्ष्मणश्च महाबलः राजा जयति सुग्रीवो राघवेणा विपालितः दासोऽहं कौसलेन्द्रस्य रामस्याक्लिष्टकर्मणः हनुमान् शत्रुसैन्यानां निहन्तार्मारुतात्मजः नारावण सहस्रं मे युद्धे प्रतिबलं भवेत् शिलाभिस्तु पादपैश्च सहस्रशः अर्दयित्वा पुरीलङ्कां विवाद्य च मैथिलीं समृद्धार्थो गमिष्यामि विपतां सर्वरक्षसाम्। जयते बिलो रामो लक्ष्मणश्च महाबलः राजा जयति सुग्रीवो राघवेणा विपालितः दासोऽहं कौसलेन्द्रस्य रामस्याक्लिष्टकर्मणः हनुमान् शत्रुसैन्यानां निहन्तार्मारुतात्मजः नारावण सहस्रं मे युद्धे प्रतिबलं भवेत् शिलाभिस्तु पादपैश्च सहस्रशः अर्दयित्वा पुरीलङ्कां विवाद्य च मैथिलीं समृद्धार्थो गमिष्यामि विपतां सर्वरक्षसाम्। जयते बिलो रामो लक्ष्मणश्च महाबलः राजा जयति सुग्रीवो राघवेणा विपालितः दासोऽहं कौसलेन्द्रस्य रामस्याक्लिष्टकर्मणः हनुमान् शत्रुसैन्यानां निहन्तार्मारुतात्मजः नारावण सहस्रं मे युद्धे प्रतिबलं भवेत् शिलाभिस्तु पादपैश्च सहस्रशः अर्दयित्वा पुरीलङ्कां विवाद्य च मैथिलीं समृद्धार्थो गमिष्यामि विपतां सर्वरक्षसाम्। जयते बिलो रामो लक्ष्मणश्च महाबलः राजा जयति सुग्रीवो राघवेणा विपालितः दासोऽहं कौसलेन्द्रस्य रामस्याक्लिष्टकर्मणः हनुमान् शत्रुसैन्यानां निहन्तार्मारुतात्मजः नारावण सहस्रं मे युद्धे प्रतिबलं भवेत् शिलाभिस्तु पादपैश्च सहस्रशः अर्दयित्वा पुरीलङ्कां विवाद्य च मैथिलीं समृद्धार्थो गमिष्यामि विपतां सर्वरक्षसाम्। जयते बिलो रामो लक्ष्मणश्च महाबलः राजा जयति सुग्रीवो राघवेणा विपालितः दासोऽहं कौसलेन्द्रस्य रामस्याक्लिष्टकर्मणः हनुमान् शत्रुसैन्यानां निहन्तार्मारुतात्मजः नारावण सहस्रं मे युद्धे प्रतिबलं भवेत् शिलाभिस्तु पादपैश्च सहस्रशः अर्दयित्वा पुरीलङ्कां विवाद्य च मैथिलीं समृद्धार्थो गमिष्यामि विपतां सर्वरक्षसाम्।
जयतेति बलो रामो लक्ष्मणश्च महाबलः राजा जयति सुग्रीवो राघवेणाभिपालितः दासोऽहं कौसलेन्द्रस्य रामस्याक्लिष्टकर्मणः हनुमान् शत्रुसैन्यानां निहन्तार्मारुतात्मजः नारावण सहस्रं मे युधे प्रतिबलं भवेत् शिलाभिस्तु पादपैश्च सहस्रशः अर्दयित्वा पुरी लंकां विवाद्य च मैथिलीं समृद्धार्थो गमिष्यामि विपतां सर्वरक्षसाम्। जयतेति बलो रामो लक्ष्मणश्च महाबलः राजा जयति सुग्रीवो राघवेणाभिपालितः दासोऽहं कौसलेन्द्रस्य रामस्याक्लिष्टकर्मणः हनुमान् शत्रुसैन्यानां निहन्तार्मारुतात्मजः नारावण सहस्रं मे युधे प्रतिबलं भवेत् शिलाभिस्तु पादपैश्च सहस्रशः अर्दयित्वा पुरी लंकां विवाद्य च मैथिलीं समृद्धार्थो गमिष्यामि विपतां सर्वरक्षसाम्। जयतेति बलो रामो लक्ष्मणश्च महाबलः राजा जयति सुग्रीवो राघवेणाभिपालितः दासोऽहं कौसलेन्द्रस्य रामस्याक्लिष्टकर्मणः हनुमान् शत्रुसैन्यानां निहन्तार्मारुतात्मजः नारावण सहस्रं मे युधे प्रतिबलं भवेत् शिलाभिस्तु पादपैश्च सहस्रशः अर्दयित्वा पुरी लंकां विवाद्य च मैथिलीं समृद्धार्थो गमिष्यामि विपतां सर्वरक्षसाम्। जयतेति बलो रामो लक्ष्मणश्च महाबलः राजा जयति सुग्रीवो राघवेणाभिपालितः दासोऽहं कौसलेन्द्रस्य रामस्याक्लिष्टकर्मणः हनुमान् शत्रुसैन्यानां निहन्तार्मारुतात्मजः नारावण सहस्रं मे युधे प्रतिबलं भवेत् शिलाभिस्तु पादपैश्च सहस्रशः अर्दयित्वा पुरी लंकां विवाद्य च मैथिलीं समृद्धार्थो गमिष्यामि विपतां सर्वरक्षसाम्। जयतेति बलो रामो लक्ष्मणश्च महाबलः राजा जयति सुग्रीवो राघवेणाभिपालितः दासोऽहं कौसलेन्द्रस्य रामस्याक्लिष्टकर्मणः हनुमान् शत्रुसैन्यानां निहन्तार्मारुतात्मजः नारावण सहस्रं मे युधे प्रतिबलं भवेत् शिलाभिस्तु पादपैश्च सहस्रशः अर्दयित्वा पुरी लंकां विवाद्य च मैथिलीं समृद्धार्थो गमिष्यामि विपतां सर्वरक्षसाम्। जयतेति बलो रामो लक्ष्मणश्च महाबलः राजा जयति सुग्रीवो राघवेणाभिपालितः दासोऽहं कौसलेन्द्रस्य रामस्याक्लिष्टकर्मणः हनुमान् शत्रुसैन्यानां निहन्तार्मारुतात्मजः नारावण सहस्रं मे युधे प्रतिबलं भवेत् शिलाभिस्तु पादपैश्च सहस्रशः अर्दयित्वा पुरी लंकां विवाद्य च मैथिलीं समृद्धार्थो गमिष्यामि विपतां सर्वरक्षसाम्। जयतेति बलो रामो लक्ष्मणश्च महाबलः राजा जयति सुग्रीवो राघवेणाभिपालितः दासोऽहं कौसलेन्द्रस्य रामस्याक्लिष्टकर्मणः हनुमान् शत्रुसैन्यानां निहन्तार्मारुतात्मजः नारावण सहस्रं मे युधे प्रतिबलं भवेत् शिलाभिस्तु पादपैश्च सहस्रशः अर्दयित्वा पुरी लंकां विवाद्य च मैथिलीं समृद्धार्थो गमिष्यामि विपतां सर्वरक्षसाम्। जयतेति बलो रामो लक्ष्मणश्च महाबलः राजा जयति सुग्रीवो राघवेणाभिपालितः
दासोऽहं कौसलेन्द्रस्य रामस्याक्लिष्टकर्मणः हनुमान् शत्रुसैन्यानां निहन्तार्मारुतात्मजः नारावण सहस्रं मे युद्धे प्रतिबलं भवेत् शिलाभिस्तु पादपैश्च सहस्रशः अर्दयित्वा पुरी लंकां विवाद्य च मैथिलीं समृद्धार्थो गमिष्यामि विपतां सर्वरक्षसाम्। जयते बिलो रामो लक्ष्मणश्च महाबलः राजा जयति सुग्रीवो राघवेणाभिपालितः दासोऽहं कौसलेन्द्रस्य रामस्याक्लिष्टकर्मणः हनुमान् शत्रुसैन्यानां निहन्तार्मारुतात्मजः नारावण सहस्रं मे युद्धे प्रतिबलं भवेत् शिलाभिस्तु पादपैश्च सहस्रशः अर्दयित्वा पुरी लंकां विवाद्य च मैथिलीं समृद्धार्थो गमिष्यामि विपतां सर्वरक्षसाम्। जयते बिलो रामो लक्ष्मणश्च महाबलः राजा जयति सुग्रीवो राघवेणाभिपालितः दासोऽहं कौसलेन्द्रस्य रामस्याक्लिष्टकर्मणः हनुमान् शत्रुसैन्यानां निहन्तार्मारुतात्मजः नारावण सहस्रं मे युद्धे प्रतिबलं भवेत् शिलाभिस्तु पादपैश्च सहस्रशः अर्दयित्वा पुरी लंकां विवाद्य च मैथिलीं समृद्धार्थो गमिष्यामि विपतां सर्वरक्षसाम्। जयते बिलो रामो लक्ष्मणश्च महाबलः राजा जयति सुग्रीवो राघवेणाभिपालितः दासोऽहं कौसलेन्द्रस्य रामस्याक्लिष्टकर्मणः हनुमान् शत्रुसैन्यानां निहन्तार्मारुतात्मजः नारावण सहस्रं मे युद्धे प्रतिबलं भवेत् शिलाभिस्तु पादपैश्च सहस्रशः अर्दयित्वा पुरी लंकां विवाद्य च मैथिलीं समृद्धार्थो गमिष्यामि विपतां सर्वरक्षसाम्। जयते बिलो रामो लक्ष्मणश्च महाबलः राजा जयति सुग्रीवो राघवेणाभिपालितः दासोऽहं कौसलेन्द्रस्य रामस्याक्लिष्टकर्मणः हनुमान् शत्रुसैन्यानां निहन्तार्मारुतात्मजः नारावण सहस्रं मे युद्धे प्रतिबलं भवेत् शिलाभिस्तु पादपैश्च सहस्रशः अर्दयित्वा पुरी लंकां विवाद्य च मैथिलीं समृद्धार्थो गमिष्यामि विपतां सर्वरक्षसाम्। जयते बिलो रामो लक्ष्मणश्च महाबलः राजा जयति सुग्रीवो राघवेणाभिपालितः दासोऽहं कौसलेन्द्रस्य रामस्याक्लिष्टकर्मणः हनुमान् शत्रुसैन्यानां निहन्तार्मारुतात्मजः नारावण सहस्रं मे युद्धे प्रतिबलं भवेत् शिलाभिस्तु पादपैश्च सहस्रशः अर्दयित्वा पुरी लंकां विवाद्य च मैथिलीं समृद्धार्थो गमिष्यामि विपतां सर्वरक्षसाम्। जयते बिलो रामो लक्ष्मणश्च महाबलः राजा जयति सुग्रीवो राघवेणाभिपालितः दासोऽहं कौसलेन्द्रस्य रामस्याक्लिष्टकर्मणः हनुमान् शत्रुसैन्यानां निहन्तार्मारुतात्मजः नारावण सहस्रं मे युद्धे प्रतिबलं भवेत् शिलाभिस्तु पादपैश्च सहस्रशः अर्दयित्वा पुरी लंकां विवाद्य च मैथिलीं समृद्धार्थो गमिष्यामि विपतां सर्वरक्षसाम्। जयते बिलो रामो लक्ष्मणश्च महाबलः राजा जयति सुग्रीवो राघवेणाभिपालितः
दासोऽहं कौसलेन्द्रस्य रामस्याक्लिष्टकर्मणः हनुमान् शत्रुसैन्यानां निहन्तार्मारुतात्मजः नारावण सहस्रं मे युद्धे प्रतिबलं भवेत् शिलाभिस्तु प्रहर्ता पादपैश्च सहस्रशः अर्दयित्वा पुरी लंकां विवाद्य च मैथिलीं समृद्धार्थो गमिष्यामि विपदां सर्वरक्षसाम्। जयते बलो रामो लक्ष्मणश्च महाबलः राजा जयति सुग्रीवो राघवेणाभिपालितः दासोऽहं कौसलेन्द्रस्य रामस्याक्लिष्टकर्मणः हनुमान् शत्रुसैन्यानां निहन्तार्मारुतात्मजः नारावण सहस्रं मे युद्धे प्रतिबलं भवेत् शिलाभिस्तु प्रहर्ता पादपैश्च सहस्रशः अर्दयित्वा पुरी लंकां विवाद्य च मैथिलीं समृद्धार्थो गमिष्यामि विपदां सर्वरक्षसाम्। जयते बलो रामो लक्ष्मणश्च महाबलः राजा जयति सुग्रीवो राघवेणाभिपालितः दासोऽहं कौसलेन्द्रस्य रामस्याक्लिष्टकर्मणः हनुमान् शत्रुसैन्यानां निहन्तार्मारुतात्मजः नारावण सहस्रं मे युद्धे प्रतिबलं भवेत् शिलाभिस्तु प्रहर्ता पादपैश्च सहस्रशः अर्दयित्वा पुरी लंकां विवाद्य च मैथिलीं समृद्धार्थो गमिष्यामि विपदां सर्वरक्षसाम्। जयते बलो रामो लक्ष्मणश्च महाबलः राजा जयति सुग्रीवो राघवेणाभिपालितः दासोऽहं कौसलेन्द्रस्य रामस्याक्लिष्टकर्मणः हनुमान् शत्रुसैन्यानां निहन्तार्मारुतात्मजः नारावण सहस्रं मे युद्धे प्रतिबलं भवेत् शिलाभिस्तु प्रहर्ता पादपैश्च सहस्रशः अर्दयित्वा पुरी लंकां विवाद्य च मैथिलीं समृद्धार्थो गमिष्यामि विपदां सर्वरक्षसाम्।